नमस्ते महोदय। नमस्ते आचार्य। नमस्ते।
सर्वेभ्यो नमः। स्वरसन्धि प्रकरणे यण् सन्धिः गतकक्षायाम् आरब्धः। आहत्य 8 सन्धयः सन्ति स्वरसन्धि प्रकरणे। यण् सन्धिः, यान्तवान्तादेश सन्धिः, गुणसन्धिः, वृद्धिसन्धिः, पररूपसन्धिः, पूर्वरूपसन्धिः, सवर्णदीर्घसन्धिः एवं प्रकृतिभावसन्धिः इति। तत्र प्रथमः सन्धिः अस्ति यण् सन्धिः इति। यण् इति आदेशः भवति, अतः यण् सन्धिः इति तस्य नाम। यण् इति आदेशः, अतः यण् सन्धिः। इको यणचि इति सूत्रम्। इकः यण् अचि एतावदेव सूत्रं, लघुसूत्रम्। अनेन लघुसूत्रेण कोटिशः उदाहरणानि साध्यन्ते। अतः लघुना उपायेन पाणिनिना बहूनि लक्ष्याणि प्राप्तानि, बहूनि उदाहरणानि प्राप्तानि। केवलम् इको यणचि तावदेव। एतत् एकं लघुसूत्रम् आजीवनं स्मरन्ति चेत् तर्हि एतस्य सूत्रस्य नियमे अंतर्भूतानि यानि उदाहरणानि सन्ति तानि सर्वाणि अपि आगच्छन्ति। इकः यण् अचि इति त्रीणि पदानि सन्ति। इकः यण् अचि। इकः इत्युक्ते प्रत्याहारः, पूर्वम् उक्तमेव। इक्, इ, उ, ऋ, लृ इति 4 वर्णाः भवन्ति। माहेश्वरसूत्रे इकारादारभ्य लृकारपर्यन्तम्। यण् इत्युक्ते हय इत्यत्र यवरल, अयवरट् लण् इति तत्र लकारपर्यन्तम्। अच् इत्युक्ते सर्वे स्वरवर्णाः अ, इ, उ, ऋ, लृ, ए, ओ, ऐ, औ। एते वर्णाः तत्र वर्तन्ते। इक् इति प्रत्याहारे, यण् इति प्रत्याहारे, अच् इति प्रत्याहारे च कृते सति एते वर्णाः तत्र अंतर्भूताः सन्ति इत्यर्थः। नाम सर्वत्र इ, उ, ऋ, लृ, यवरल एवं कथनस्य अपेक्षा नास्ति। इक् इति वदामः तर्हि तत्र एते वर्णाः अंतर्भवन्ति। अतः तस्यैव नाम भवति प्रत्याहारः। प्रत्याहारः इत्युक्ते संक्षेपः इत्यर्थः। नो चेत् सर्वत्र यत्र यत्र इक् इति आवश्यकं तत्र सर्वत्रापि इ, उ, ऋ, लृ एवमेव वक्तव्यं भवेत्। तर्हि सर्वत्र दीर्घं सूत्रं भवेत्। अतः प्रत्याहारः इति कश्चन उपायः पाणिनिना कल्पितः, पूर्वाचार्यैः अपि कल्पितः। केवलं पाणिनेः एव आरम्भः जातः इति नास्ति। पूर्वमपि प्रत्याहारः आसीत्। पाणिनिना भिन्न प्रत्याहाराः स्वीकृताः। तत्र इकः इत्युक्ते षष्ठी विभक्तौ वर्तते। इकः, अतः इकः स्थाने इत्यर्थः। यण् इति प्रथमा विभक्तौ अस्ति, प्रथमैकवचने अस्ति, अतः आदेशः इत्यर्थः। अचि इति सप्तम्यां वर्तते, अतः निमित्तम् इत्यर्थः। तर्हि पदत्रयस्य परिचयं यदि प्राप्नुमः तर्हि सूत्रस्य अर्थमपि जानीमः। कथम् इति चेत् इकः इति षष्ठ्यन्तमस्ति खलु, तर्हि इकः स्थाने यण् आदेशः भवति अचि निमित्ते सति, अचि परे इति। तर्हि प्रत्येकं पदस्य अर्थं यदि जानीमः तर्हि सूत्रस्य अर्थमपि स्वयमेव वयं ज्ञातुं शक्नुमः। स एव अर्थः कौमुद्यां लिखितः। इकः स्थाने यण् स्यात् अचि संहितायां विषये। संहिता इति पूर्वम् उक्तमेव। सन्धिः कर्तुम् इष्यते चेत् अनेन सूत्रेण यण् आदेशो भवति इति। उदाहरणानि दत्तानि। शुद्ध्युपास्यः, मध्वरिः, धात्रंशः, लाकृतिः इति।
सुध्योपास्यः सुधीभिः उपास्यः देवः विष्णुः विद्वद्भिः उपासितुं योग्यः सेवितुं योग्यः विष्णुः सुध्योपास्यः विष्णुः देवः इत्यर्थः। अत्र समस्तं पदं सुधीभिः उपास्यः इति तृतीया तत्पुरुष समासः अस्ति। अतः संधिः नित्यः, समासे तु संधिः नित्यः खलु। सुधी उपास्यः सुधीभिः उपास्यः इति विग्रहवाक्यं, सुध्युपास्यः इति समस्तं वाक्यं, समस्तं पदं। तर्हि सुधी उपास्यः इति वर्तते। सुधी उपास्यः, सुधी इति ईकारान्त शब्दः, ईकारान्त पुल्लिङ्गः, एवं उपास्यः इति वर्तते, उपासितुं योग्यः इत्यर्थे। सुधी इति ईकारः वर्तते, उपास्यः इति उकारः वर्तते। सुधी इति ईकारः इक् वर्तते, इ ऊरु लृ इति उक्तम्। इ इत्युक्ते सर्वे भेदाः स्वीक्रियन्ते, ह्रस्वदीर्घप्लुताः इति सर्वे भेदाः अपि इक् प्रत्याहारे भवन्ति। अतः सुधी इति ईकारः अपि इक् एव भवति। इकः स्थाने यण्, यण् इत्युक्ते कः, यकारः, यतोहि इ इति प्रथमः, यण् इत्यत्र यकारः अपि प्रथमः। अतः ईकारस्य नाम इकः स्थाने यण् इत्युक्ते यकारः भवति। कदा, अचि परे इति उक्तम्। अत्र उकारः अच् वर्तते, स्वरवर्णः अस्ति। अतः ईकारस्य स्थाने यकारः आदेशो भवति। यकारः आदेशः भवति चेत् ईकारः न दृश्यते। ईकारस्य स्थाने आदेशः, आदेशः इत्युक्ते शत्रुवत् तस्य स्थाने आक्रमणं करोति, तर्हि ईकारः गतः, तस्य स्थाने इदानीं यकारः आगतः। यकारः नाम व्यञ्जनं, हलन्तं, हल्। इदानीं सुधुयु इति जातं। सुधुयु अग्रे उपास्यः इति वर्तते, मेलयामश्चेत् सुध्युपास्यः इति जातं। नाम वर्णानाम् अत्यन्तं सामीप्यं जातं। सुधी उपास्यः इत्यवस्थायां सुधी इति पृथक्, उपास्यः इति पृथक् आसीत्। इदानीं यदा सन्धिं कुर्मः तर्हि वर्णानाम् इतोपि सामीप्यं जातं, यतोहि यु इति व्यञ्जनं पुनः उ इति स्वरः, तर्हि मेलनेन यु इति जातम्, अत्यन्तं सामीप्यं जातं। तेन यण् सन्धिः जातः, सुध्युपास्यः इति रूपं सिद्ध्यति। एवमेव द्वितीयमस्ति मध्वरिः। मध्वरिः इत्युक्ते मधुनामक राक्षसस्य शत्रुः। कः? विष्णुः, मधुसूदनः इति उच्यते। अतः मधुः इति अत्र कश्चन राक्षसः, तस्य अरिः नाम शत्रुः। मधोः अरिः मध्वरिः इति षष्ठी तत्पुरुषसमासः अत्र वर्तते। मधु इति उकारः, इक्, इ उ इति द्वितीयः वर्णः। अतः यण् इत्यत्र य व द्वितीयः वर्णः वकारः आदेशो भवति। अतः मधुवु अरिः, उकारः गतः, उकारस्य स्थाने एव वकारः आदेशः। मधुवु अरिः योजनेन मध्वरिः इति जातं, तावदेव। अतः अत्र उकारस्य स्थाने वकारः इति कृत्वा यण् सन्धिः। यण् सन्धिः इत्युक्ते केवलं यकारः एव इति न, य व र ल चत्वारः अपि भवन्ति। तृतीयमस्ति धात्रंशः इति उदाहरणं। धातृ अंशः, धातुः अंशः, ब्रह्मणः भागः इत्यर्थः। धातुः अंशः, धात्रंशः इति षष्ठी तत्पुरुषसमासः। धातृ इति ऋकारः, इ उ ऋ लृ इक्, इक् प्रत्याहारे ऋकारः अस्ति। अग्रे अ इति स्वरवर्णः अस्ति, अच् अस्ति। अतः ऋकारस्य स्थाने रेफः भवति, रकारः आदेशो भवति। धातृ अंशः धात्रंशः इति रूपं सिद्ध्यति। एवमेव लाकृतिः इति लृकारस्य, लृ आकृतिः,
लृवर्णस्य आकृतिः इत्यर्थः। लृ इति स्वरवर्णः अस्ति, तस्य स्थाने लकारः। लृ इति स्वतन्त्रः स्वरवर्णः, तत्र लकारः पुनः ऋ इति न स्वीकर्तव्यम्। इ उ ऋ लृ इति लृ इति स्वतन्त्रः एव स्वरवर्णः अस्ति। लृ आकृतिः इति लृकारस्य स्वरवर्णस्य स्थाने यण् इत्युक्ते लकारः आदेशो भवति। ल आकृतिः लाकृतिः इति लुः आकृतिः इत्यर्थः, नाम लकारस्य आकारः इति तात्पर्यम्। लाकृतिः इति उदाहरणं सिद्ध्यति। एवञ्च इक् इत्युक्ते इ उ ऋ लृ, यण् इत्युक्ते य व र ल। अतः एकैकस्य उदाहरणं दर्शितवान्। शुद्ध्युपास्यः इति इकारस्य, एवं मध्वरिः इति उकारस्य, धात्रंशः इति ऋकारस्य, लाकृतिः इति लृकारस्य। एवं क्रमशः य व र ल इति आदेशाः भवन्ति। तेन शुद्ध्युपास्यः, मध्वरिः, धात्रंशः, लाकृतिः इति एतानि उदाहरणानि सिद्ध्यन्ते। एवमेव कानिचन उदाहरणानि वयं द्रष्टुं शक्नुमः। यदि अपि, यद्यपि, यदि अपि, यद्यपि। इकारः अस्ति, अतः यणादेशः यद्यपि। एवं इति अपि, इत्यपि। पितृ अंशः, पित्रंशः। मनु अंतरं, मन्वन्तरं। घसलृ आदेशः, घसलादेशः। लृकारस्य उदाहरणानि बहु न्यूनानि, अन्येषाम् उदाहरणानि तु लभ्यन्ते। लृकारस्य कानिचन्येव उदाहरणानि भवन्ति, तथापि आवश्यक एव वर्णः। महोदय अर्थः कः घस्लृहि इत्यस्य? इति लुङ्सनोर् घसलृ इति एकं सूत्रमस्ति। तेन सूत्रेण घसलृ इति आदेशो भवति, अघसत् इत्यादि रूपाणि साध्यन्ते। घसलृ इति आदेशः व्याकरणशास्त्रे लुङ्सनोर् घसलृ इति सूत्रेण तत्र आदेशो विहितः। यथा हन्तुम् इच्छति, जिघांसति। एवमेव अघसत् इति लुङ् लकारे हन् धातोः रूपं भवति। अघसत् इत्युक्ते अहन् कारितवान् इत्यर्थः। तत्र हन् धातोः स्थाने घसलृ इति आदेशो भवति। अतः घसलृ आदेशः, घसलादेशः इति व्यवहारे एतस्य प्रयोगः नास्ति। लौकिकप्रयोगे, लौकिकव्यवहारे प्रयोगो नास्ति, परन्तु व्याकरणशास्त्रे घसलृ इति आदेशः भवति इति वक्तुं, घसलादेशो भवति इति वक्तुं शक्यते। अतः अस्य वर्णस्य उदाहरणानि अल्पानि सन्ति, तथापि वर्तन्ते। इति आह, इत्याह एतादृश प्रयोगान् वयं बहुवारं बहुधा बहुत्र शृणुमः, पश्यामः, पठामः। तदा एतस्य सूत्रस्य स्मरणं कर्तव्यं। यत्र कुत्रापि यण् दृश्यते तर्हि यण् सन्धिः। यण् सन्धिः इत्युक्ते इको यणचि। इको यणचि इत्युक्ते इकः स्थाने यण् स्यादचि संहितायां विषये, एतावत् स्मर्तव्यं। तर्हि दशवारम् एकवारम् एवं स्मरामः तर्हि आजीवनम् एतत् सूत्रं न विस्मरामः। इको यणचि इति सूत्रं मया विस्मर्तव्यम् इति भवन्तः चिन्तयन्ति चेदपि न भवति। यतोहि अस्माकं तथैव अभ्यासः। कियद्वारं वयम् अस्माभिः इको यणचि इति स्मृतम् इति स्मरणे एव नास्ति। प्रायशः लक्षवारम् एतावता स्मृतं स्यात्। यतोहि बहुभ्यः वर्षेभ्यः पठन्तः स्मः, पाठयन्तः स्मः। तथैव भवन्तः अपि यत्र कुत्रापि गद्यं पठन्ति, नाम यत्किमपि काव्यं पठन्ति, अथवा नियमान् पठन्ति, शास्त्राणि पठन्ति, कथाः पठन्ति, तर्हि यण् सन्धेः उदाहरणानि तु लभ्यन्ते एव। एवं वारं वारम् उदाहरणानि पश्यामः, सूत्रं स्मरामः, सूत्रार्थं स्मरामः, तर्हि तत् सूत्रं सर्वदा मनसि तिष्ठति। तेन वयं वार्तालापावसरेपि यण् सन्धिसहित, नाम सन्धिसहितरूपाणि पदानि, वाक्यानि वक्तुं शक्नुमः। नाम क्रमशः अस्माकं भाषा सौन्दर्यं वर्धते। तदर्थं सन्धिः, समासः, कारकम् एवम् एतादृशानाम् आवश्यकता भवति, अपेक्षा भवति।
एतद् ह्यः एव उक्तं कर्मण्येकं वचस्येकं मनस्येकं महात्मनां कर्मण्यन्यत् वचस्यन्यत् मनस्यन्यत् दुरात्मनाम् इत्यत्र यण्सन्धेः उदाहरणं वयं द्रष्टुं शक्नुमः। कर्मणि एकं महात्मनां कर्मणि एकमेव भवति, वचसि अपि एकमेव भवति, मनसि अपि एकमेव भवति। नाम अन्तः एकं बहिः एकम् इति तेषां न भवति। परन्तु ये दुरात्मानः सन्ति, दुष्टाः सन्ति, दुर्जनाः सन्ति, तेषां कर्मणि अन्यत्, वचसि अन्यत्, मनसि अन्यत्। ते कर्म अन्यदेव कुर्वन्ति, वाचा अन्यदेव वदन्ति, मनसि अन्यदेव चिन्तयन्ति। अतः ते कदापि विश्वासार्हाः न भवन्ति इति वक्तुम् अयं श्लोकः उक्तः। अत्र सर्वत्रापि इकारस्य स्थाने यण् वर्तते, अतः यण् सन्धिः अस्माभिः द्रष्टुं शक्यते। एवमेव बहूनि उदाहरणानि सन्ति, भवन्तः वक्तुं शक्नुवन्ति। स्मरन्ति वा? एवमेव पदं वा श्लोकं वा स्मरन्ति चेत् वदन्तु, अभ्यासो भवति। इक् भवेत् पूर्वम्, अनन्तरम् अच् भवेत्। अच् इत्युक्ते असमानवर्णः भवेत्। एतद् मया पूर्वकक्षायाम् उक्तम्। अकारस्य पुरतः अकारः एव न भवेत्, नाम इकारस्य पुरतः इकारः एव न भवेत्, उकारस्य पुरतः उकारः एव न भवेत्। अच् इत्युक्ते असमानः अच्। इक् भवेत् पूर्वम्, इ उ ऋ लृ इति पूर्वं भवेत्, अनन्तरम् असमानः स्वरवर्णः कोऽपि वा भवितुं शक्यते। यथा इदानीं यदि, अपि, यद्यपि इति उक्तं। यदि इति इति एतद् उदाहरणं यण् सन्धेः न भवति। यदि इति, यदीति इति सवर्णदीर्घो भवति। अतः असमानः स्वरवर्णः भवेदिति तात्पर्यम्। आचार्य इदानीं सन्धिविच्छेदं करणीयं वा? न न, एकमेव अन्यत् उदाहरणं भवन्तः वदन्तु इति भवतां स्मरणे यदस्ति। अहं वदामि महोदय। क्रमशः एकैकं। वधू आसनं, वध्वासनं। वधू आसनं, वध्वासनं, समीचीनम्। इति, अत्र, इत्यत्र। समीचीनम्। मातृ अंशः, मात्रंशः। समीचीनम्। इतोपि? अनु प्लस अयः अन्वयः। समीचीनम्। गुरु आदेशः, गुरुवादेशः। गुरु आदेशः, गुरुवादेशः, समीचीनम्। ओके, समीचीनम्। एवमेव भवद्भिः अन्यानि उदाहरणानि अन्वेष्टव्यानि, ज्ञातव्यानि। तदा एव सूत्रम् अधिगतं भवति, सूत्रं मनसि तिष्ठति। सूत्रं तिष्ठति चेत् अन्यत् सर्वं नापेक्षते। सूत्रमेव, सूत्रम् अतः अल्पाक्षरमसन्दिग्धं सारवद् विश्वतोमुखम् अस्तो भुवनमध्यं च सूत्रं सूत्रविदो विदुः इति उक्तमस्ति। अतः अल्पाक्षरेण वयं बहुविध उदाहरणानि साधयितुं शक्नुमः अथवा प्रतिपादयितुं शक्नुमः, वक्तुं शक्नुमः। अस्तु, इदानीं यण् सन्धिः समाप्तः। इको यणचि, इकः स्थाने यण् स्यात् अचि संहितायां विषये इति। इदानीं यान्तवान्तादेशसन्धिः इति उच्यते। यान्तवान्तादेशसन्धिः। यान्त इत्युक्ते यकारान्तः, वान्त इत्युक्ते वकारान्तः। कः आदेशः? यकारान्तः आदेशः भवति, एवं वकारान्तः अपि आदेशो भवति इति कृत्वा तस्य नाम तथैव जातं, यान्तवान्तादेशसन्धिः इति। नाम तस्य कार्यानुसारं तस्य नाम अपि तथैव जातं। व्यवहारेपि तथैव भवति खलु। कश्चित् किमपि कार्यं कुर्वन् भवति, तर्हि तस्य नाम अपि तथैव भवति। यथा कश्चित् विष्णुभक्तः अस्ति तर्हि वैष्णवः इति उच्यते, शिवभक्तः अस्ति शैवः इति उच्यते। तद्वत् तस्य क्रियानुसारं कार्यानुसारं तस्य नाम अपि तथैव भवति। अत्रापि एवमेव यकारान्तः आदेशः इति कृत्वा यान्तादेशः, वकारान्तः आदेशः इति कृत्वा वान्तादेशः, तद् मिलित्वा यान्तवान्तादेशः इति उच्यते। एतन्निमित्तं सूत्रमस्ति एचो यवायावः।
एचो यवायावः। अत्र स्पष्टतया पठनीयम् एचो यवायावः। यवायावः इत्यत्र किमपि किमपि पठन्ति किमपि किमपि वदन्ति कदाचित्। अत्र पदद्वयमस्ति एचः अयवायावः। एचः एचः इत्युक्ते एच् इति प्रत्याहारः। प्रत्याहारः नाम ए ओ ऐ औ इति चत्वारः वर्णाः मुख्यवर्णाः। अयवायावः इति समस्तं पदमस्ति। तत्र ऐ अव् आय् आव् इति चत्वारः आदेशाः सन्ति। पश्यन्तु एच् इति ए ओ ऐ औ इति चत्वारः वर्णाः सन्ति। आदेशाः कति? चत्वारः। तर्हि भवन्तः सूत्रस्य अर्थं वक्तुं शक्नुवन्ति। अत्र इको एणचि इत्यस्मात् अचि इति अनुवर्तते। नाम यत् पदं यस्मिन् सूत्रे नास्ति तत् पूर्वसूत्रात् अनुवर्तनीयं भवति, पूर्वसूत्रात् स्वीकरणीयं भवति। अत्र अचि इति पदम् अस्मिन् सूत्रे नास्ति, पूर्वसूत्रात् स्वीक्रियते, पूर्वसूत्रात् अनुवर्तते। सर्वत्र वक्तव्यमिति नास्ति। एचो यवायावः अचि इति पुनः वक्तव्यं नास्ति, पूर्वसूत्रात् स्वीकर्तुं शक्यते। इयम् अनुवृत्तिव्यवस्था पाणिनीयव्याकरणे वर्तते। अत्र अचि इति पदम् अनुवर्तते। एचः इति षष्ठ्यां वर्तते, यथा इकः इति। इको एणचि इत्यत्र इकः इतिवत् एचः इति षष्ठ्यां वर्तते। अयवायावः इति प्रथमाविभक्तौ बहुवचने अस्ति, अतः आदेशः इति ज्ञायते। अचि इति सप्तम्याम् अस्ति, अतः निमित्तमिति ज्ञायते। तर्हि सूत्रस्य अर्थं वक्तुं शक्नुवन्ति वा? यथा इकः इति अस्ति, इकः स्थाने, यण् इति वर्तते, यण् आदेशः, अचि इति सप्तम्याम् अस्ति, अचि परे। तद्वत् अत्र लिखितः अर्थः न, भवद्भिः यः अवगतः अर्थः तं वदन्ति वा? एचः एचः स्थाने अयवायावः आदेशः भवति। आदेशाः भवन्ति। आदेशाः भवन्ति अचि निमित्ते। अचि निमित्ते, अचि परे, तावदेव। तर्हि पश्यन्तु, तत्र कौमुद्यां कः अर्थः लिखितः इत्यपि भवद्भिः स्मरणीयं नास्ति। यदि एतं नियमं मनसि स्मरन्ति, एचः इति षष्ठ्याम् अस्ति, अतः एचः स्थाने इत्यर्थः। अयवायावः इति प्रथमाविभक्तौ अस्ति, अतः एते आदेश, बहुवचने अस्ति, अतः एते आदेशाः भवन्ति। एवम् अचि इति अनुवर्तते इको एणचि इत्यस्मात्। निमित्तं तु आवश्यकं खलु सर्वत्रापि। तर्हि अचि इति सप्तम्याम् अस्ति, अचि परे। तर्हि एचः स्थाने अयवायावः आदेशाः भवन्ति अचि परे, सूत्रार्थः जातः। स एव अर्थः अत्र लिखितः। एचः क्रमात्। क्रमात् इति किमर्थमिति चेत् ए ओ ऐ औ इति चत्वारः सन्ति, एवम् ऐ अव् आय् आव् इति चत्वारः सन्ति, अतः क्रमेण भवति। नाम एकारस्य स्थाने अय् आदेशः, ओकारस्य स्थाने विपरीतं जातम्, अत्र ए ओ ऐ औ इति भवेत्। किञ्चित् एकवारं परिवर्त्य एव वदामि, महासम्भ्रमः मास्तु। ए ओ ऐ औ यथा प्रत्याहारः तथा ए ओ ऐ औ, अतः क्रमेण आदेशाः भवन्ति। ए ओ ऐ औ, यतोहि माहेश्वरसूत्रे ए ओङ् ऐ औच् इति सूत्रम्, अतः एच् प्रत्याहारः इत्युक्ते ए ओ ऐ औ इति भवति। तेनैव क्रमेण ए इति अस्ति चेत् अय् आदेशः, ओ अस्ति चेत् अव्, ऐ अस्ति चेत् आय्, औ अस्ति आव्, एवं क्रमेण आदेशाः भवन्ति इति। चत्वारः स्थानिनः, चत्वारः आदेशाः, अतः क्रमाद् इति लिखितम्। अतः एकारस्य स्थाने अहम् आव् करोमि इति कश्चित् उद्दण्डः वदति चेत् अनुमतिर्नास्ति, यतोहि क्रमाद् इति उक्तम्। अतः एकारस्थाने ऐ एव भवति, ओकारस्थाने अव् एव भवति, एवं क्रमेण। तदेव लिखितम् एचः क्रमाद् अय् अव् आय् आव् एते आदेशाः स्युः अचि परे इति। तर्हि सूत्रार्थः स्पष्टः। अत्र कस्यापि सन्देहः कदाचित् न स्यात्, यतोहि स्पष्टतया अस्ति। यदि अनेन क्रमेण अवगच्छामः तर्हि सन्धिप्रकरणे
सर्वेषां सूत्राणां वयं सुलभतया अवगमनं कर्तुं शक्नुमः। उदाहरणं पश्यामः। यथा पूर्वमुक्तम् एकारः अस्ति चेत् अय, ओकारः अस्ति चेत् अव, ऐकारः अस्ति चेत् आय, औकारः अस्ति चेत् आव् इति क्रमेण आदेशाः भवन्ति इति उक्तं। तद्वत् अत्रापि चत्वारि स्थानानि सन्ति, चत्वारः आदेशाः सन्ति, अतः चत्वारि उदाहरणानि दत्तानि। हरये इति वर्तते। हरये, हरये चतुर्थे एकवचने हरये। हरे ए इति भवति। हरे ए तो ङे प्रत्ययः चतुर्थ्यां ङेभ्याम्भ्यस् खलु, तत्र ए इति अवशिष्यते, अतः हरे ए। हरे इति एकारः अस्ति, तर्हि कः आदेशः? अय आदेशः। एकारस्य स्थाने, एचः स्थाने इत्युक्तं खलु, अतः एकारस्य स्थाने अय आदेशः। अग्रे कः वर्णः अस्ति? अच्। अच् अत्र कः? एकारः भवतु, कोऽपि वा वर्णः भवतु, अत्र एकारः वर्तते, अतः एकारस्य स्थाने अय आदेशः। एचो यवायावः इति सूत्रेण। तर्हि एकारस्य स्थाने अय भवति चेत् हरु अय ए योजयन्तु। हाराय ए, हाराये, तावदेव। हरु इति व्यञ्जनमस्ति, अग्रे स्वरः, तर्हि हारा इति जातं। यु ए ये, तर्हि हाराये इति जातं, तावदेव। अतः अत्र एकारस्य स्थाने यदा अय आदेशो जातः तदा इतोपि वर्णानां सामीप्यं जातं। वर्णानां सामीप्यं नाम एवं रूपेण अन्यः कोऽपि मध्ये नास्ति, नो चेत् किं भवति? स्वरद्वयं भवति। अत्र हरे ए इति पृथक् भवति। हरे ए इति योजयितुं न शक्नुमः। व्यञ्जनं स्वरं च योजयितुं शक्नुमः, क्वचित् स्वरं स्वरं च योजयितुं शक्नुमः, यथा सवर्णदीर्घादिषु, परन्तु अत्र तादृशः अवसरः नास्ति व्यवहारे। हराये इत्यत्र अत्यन्तं सामीप्यं जातम्, अतः यान्तवान्तादेशसन्धिः जातः, नाम यान्तादेशसन्धिः अत्र वर्तते। एवमेव द्वितीयम् अस्ति उदाहरणं विष्णवे। विष्णो ए, विष्णो ए ओकारः वर्तते, तर्हि ओकारस्य स्थाने अवु आदेशः। ओकारः गतः, तर्हि विष्णु अव ए विष्णवे इति जातम्। एवमेव नायकः। नै अकः। नै इति नी धातुः, नयति इति नायकः। नै इति भवति। नै अकः। नै इति ऐकारः वर्तते, ऐकारस्य स्थाने आय आदेशो भवति, तर्हि नाय न आय अकः नायकः, तावदेव। अत्र बहुकार्यं किमपि नास्ति, केवलं मूलं ज्ञातव्यं, कः वर्णः अस्ति इति ज्ञातव्यं। कः वर्णः अस्ति चेत् कः सन्धिः भवति इति अस्माभिः स्मर्तव्यं, तावदेव। नायकः नाय इति जातं, तर्हि नायकः विनायकः एवम्। अत्र आय आदेशो वर्तते, अतः यान्तवान्तादेशसन्धिः। एवमेव पावकः। पौ अकः। पुनाति इति पावकः। पौ पू धातुः, पौ इति भवति। पौ अकः, औकारः वर्तते। औकारस्य आवादेशे पाव अकः, आवादेशे पु आव अकः योजने पावकः इति यान्तवान्तादेशसन्धिः वर्तते। एवमेव कानिचन उदाहरणानि। कपे ए कपये, यथा हरे ए हरये तद्वत्। भानो ए भानवे। एकारः नाम एकारः अस्ति चेत् अय, ओकारः अस्ति चेत् अव, अतः अत्र वकारः, अत्र यकारः, तावदेव। एवमेव ध्यायति इति ध्यायकः। ध्यै चिन्तायाम् इति अस्ति, ध्यायति। ध्यै अकः ध्यायकः। एवमेव लून् छेदने लावकः, यः कर्तयति सः लावकः। लुनाति इति लावकः। लौ अकः लावकः इति भवति। एवं रूपेण बहूनि उदाहरणानि। तत्र सन्धि कर्तुं यदा सन्धिं करणसमये तत्र पूर्वपदस्य अपि अर्थः भवति, परपदस्य अपि एकः अर्थः भवति इति साधारणनियमः खलु महोदय। तत्र पौ इत्यत्र कः अर्थः इति, एवमेव नौ इति अत्र पृथक् एकं पूर्वं वा अत्र वा अर्थः अस्ति। नाम सर्वत्र भवेदिति नास्ति, नाम सन्धिः वर्णयोः भवति।
अतः कदाचित् वर्णस्य अर्थः नास्ति चेदपि चिन्ता नास्ति, सर्वत्र वर्णस्य अर्थः भवति इति न। अत्र पौ इति वर्णद्वयमस्ति, पकारः औकारः, केवलम् औकारः नास्ति। पौ इति मूलं पू इति, पूञ् पवने, पुनाति पुनीते, पू धातुः दीर्घः, पूञ् पवने। तर्हि पू इत्यस्य वृद्धौ पौ इति भवति, अचोञ्णिति इति सूत्रेण वृद्धौ पौ। एवमेव नै इत्यत्रापि णीञ् प्रापणे इति धातुः, नयति अस्ति खलु, नीञ् तत्र नी इति भवति, णीञ् इत्यत्र णकारस्य नकारो भवति, पुनः ञकारः गच्छति, नी नयति नी। ईकारस्य वृद्धिः इत्युक्ते ऐकारः, अचोञ्णिति इति सूत्रेण वृद्धिर्भवति, तर्हि नै इति भवति, नी नै पू पौ। इकारस्य वृद्धिः इत्युक्ते ऐकारः, उकारस्य वृद्धिः इत्युक्ते औकारः। अतः अवगतं वा? अस्तु महोदय, पुनः एकवारं अत्र धातु रूट् नी इत्यस्य नै इति जातं। तस्य प्रक्रिया कृदन्तप्रक्रिया अस्ति। अयं नायकः इति शब्दः कृदन्तशब्दः अस्ति, कृदन्तशब्दः। तत्र नायकः, पावकः, कारकः इत्यादि शब्दाः भवन्ति। नी प्रक्रियां वदामि एकवारं, यदि नाम आवश्यकता अस्ति चेत्, अपेक्षा अस्ति चेत् वदामि। नी प्लस् णुवुल् इति अस्ति, णुवुल् तृचौ इति सूत्रेण णुवुल् प्रत्ययः, नयति इत्यर्थे नी धातोः णुवुल् प्रत्ययः। नी प्लस् णुवुल्, णुवुल् इत्यत्र नकारः गच्छति, नाम नकारः गच्छति नाम चुटु इति सूत्रेण इत्संज्ञा भवति, तस्य लोपो भवति। णुवुल् इत्यत्र लकारस्य हलन्त्यं सूत्रेण इत्संज्ञा भवति, लोपो भवति। तर्हि वु इति अवशिष्टं, नी प्लस् वु। इदानीं वु इति यः प्रत्ययः अस्ति सः णुल् प्रत्ययः खलु, तत्र णित् वर्तते, णित् अस्ति चेत् अचोञ्णिति इति सूत्रेण णित् प्रत्ययः अग्रे अस्ति चेत् अजन्ताङ्गस्य वृद्धिः भवति। अजन्ताङ्गं किमत्र इत्युक्ते नी इति ईकारस्य वृद्धिर्भवति। ईकारस्य वृद्धिः इत्युक्ते ऐकारः खलु, ऐकार ऐ। पुनः अत्र वु इति एकारः खलु, इकारस्य वृद्धिः कथं भवति? एकारः वृद्धिः इत्युक्ते ऐकारः, ऐ। गुणः इत्युक्ते एकारः। वुकारस्य अक युवोरनाकौ इति अकादेशो भवति, नै अक इति जातम्। अथवा पूर्वमपि अकादेशः कर्तुं शक्यते, कोऽपि क्लेशो नास्ति। एवञ्च नै अक, एवं तत्र मूलम् एवमस्ति। सन्धिः कुत्र प्रवर्तते इत्युक्ते अस्याम् अवस्थायां प्रवर्तते, अतः पूर्वप्रक्रिया न दत्ता। एचो यवायावः इति सूत्रेण यान्तवान्तादेशसन्धिः कस्मिन् सन्दर्भे प्रवर्तते इति चेत् नै अकः इत्यवस्थायां प्रवर्तते। किमर्थम् इति चेत् एचो यवायवः खलु, एच् लभ्येत, एच् नाम ए ओ ऐ औ। इदानीं नी इत्यस्य वृद्धौ ऐ इति लभ्यते, ऐ इति चेत् एच् अस्ति, पुनः अकः इति अग्रे स्वरवर्णः अस्ति, अच् अस्ति, अतः इदानीम् एतत् सूत्रं प्रवर्तते। अतः नी प्लस् णुल् इत्यवस्थायाम् एतत् सूत्रं न प्रवर्तते, अतः तस्मिन् सन्दर्भे एतस्य सूत्रस्य प्रवृत्तिः न दर्शिता। नै अकः इति साक्षात् वयं पश्यामश्चेत् सत्यं न ज्ञायते, अस्य मूलम् एवमस्ति। नयति इति नायकः, पुनाति इति पावकः, एवमेव पू इत्यत्रापि एवमेव। पू इति अस्ति, ऊकारस्य अचोञ्णिति वृद्धौ पौ, ऊकारस्य वृद्धिः इत्युक्ते औकारः, पौ इति। अग्रे एवमेव णुल् अस्ति, उकारस्य अकादेशः अक इति वर्तते, औकारस्य आवादेशो भवति पावकः एव। अवगतं वा? एवमेव वयं भगवद्गीतायामपि पठामः, द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च, क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते इति द्वाविमौ इति अस्ति। द्वौ इमौ, द्वौ औकारः अस्ति,
तर्हि कः आदेशः भवति? औ औ आव् अस्ति आव् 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 औ अस्ति चेत् आव् ऐ अस्ति चेत् आय् तावदेव एवं स्मर्तव्यम्। एवमेव कराविव शरीरस्य नेत्रयोरिव पक्ष्मणि अविचार्य प्रियं कुर्यात् तन्मित्रं मित्रमुच्यते। मित्रस्य लक्षणावसरे प्रतिपादनावसरे अच्छा दोस्त गुड फ्रेंड कः इत्यवसरे सुभाषितरत्नभाण्डागारे उक्तम्। कराविव शरीरस्य नेत्रयोरिव पक्ष्मणि अविचार्य प्रियं कुर्यात् तन्मित्रं मित्रमुच्यते। इदानीं कश्चित् ताडयितुम् आरब्धः तर्हि झटिति वयं हस्तम् एवं कुर्मः खलु। तर्हि शरीरस्य रक्षणार्थं यथा करौ झटिति कर्मणि प्रवृत्तौ भवतः एवं नेत्रयोरिव पक्ष्मणि पक्ष्म इत्युक्ते ऐब्रो एतत् नाम यदि कश्चित् नेत्रयोः समीपम् आगतवान् चेत् एवं वयं निमीलनं कुर्मः। एवं नेत्रयोः रक्षणावसरे पक्ष्म सहायकं भवति, शरीरस्य रक्षणावसरे करौ सहायकौ भवतः। तौ अविचार्य नाम शरीरस्य रक्षणावसरे शरीरं न पृच्छति ए करः भवान् सहायं करोतु मम शरीरस्य इति न पृच्छति, झटिति स्वस्य कर्तव्यमिति करोति। एवं पक्ष्मपि तथैव नेत्रस्य सङ्कष्टमागतं तर्हि पक्ष्म न विचारयति, न पृच्छति किं भवतां करोमि वा संरक्षणं न वा इति न पृच्छति, अविचार्य प्रियं कुर्यात्। तद्वत् मित्रमपि फ्रेंड यः वर्तते सः मित्रम् अन्यः यः मित्रं वर्तते सुहृद् वर्तते सखा वर्तते सः पृच्छति चेदेव अहं सहायं करोमि इति न पृच्छति चेदपि तस्य स्थितिं दृष्ट्वा सः स्वयमेव प्रवर्तेत इति मित्रस्य स्वरूपकथनावसरे कराविव इति उक्तं। करौ इव करौ इति अस्ति हस्तौ करौ इव कराविव। तत्रापि एवमेव एकम् उदाहरणं केवलं दर्शितं, बहूनि उदाहरणानि भवद्भिः अन्वेष्टुं शक्यन्ते भिन्नभिन्नग्रन्थेषु भिन्नभिन्नकाव्येषु, केवलम् उदाहरणमात्रं स्वीकृतम्। अस्तु, अग्रे वान्तोयि प्रत्यये इति यान्तवान्तादेशस्यैव अपरः कश्चित् नियमः अस्ति। वान्तः यि प्रत्यये केवलं वान्तः नाम वकारान्तविषये। वकारान्तः इत्युक्ते अवु आव् एतौ आदेशौ। तर्हि ओकारः औकारश्च स्वीकर्तव्यः। वान्तः इत्युक्ते वकारः अन्तः यस्य सः वान्तः। वान्तः इत्युक्ते वमनं कृतवान् इति अर्थः न। वान्तः इति वकारः अन्तः यस्य सः अवु आव्। वम धातौ वमति इत्यस्यापि वान्तः इत्येव भवति, परन्तु तद् नास्ति। शान्तः वान्तः इतिवत् तद् नास्ति। वान्तः इति वकारः अन्तः यस्य सः। अत्र सन्दर्भवशात् वान्तः इत्युक्ते अवु आव् एतौ एव स्वीकर्तव्यौ। यि प्रत्यये इत्युक्ते यकारादौ प्रत्यये यकारे। यि इत्युक्ते यु यौ यः यि यथा अचि इति सप्तम्यां भवति तद्वत् यु इति सप्तम्यां यि इति भवति। यि इत्युक्ते यकारे यकारे प्रत्यये इत्यर्थः। तर्हि सूत्रार्थः कथं भवति इति चेत् यकारादौ प्रत्यये परे ओदौतोः अवु आव् एतौ स्तः। यकारादौ प्रत्यये परे नाम यकारादि प्रत्ययः कोऽपि प्रत्ययः तद्धितप्रत्ययो वा कृत्प्रत्ययो वा कोऽपि प्रत्ययः भवितुं शक्यते। तदा पूर्वं यदि ओकारः औकारः यदि भवतः तर्हि तयोः स्थाने क्रमेण अवु आव् एतौ स्तः यथा पूर्वमुक्तम्। अत्र केवलं यान्तः नास्ति, वान्तः तावदेव। उदाहरणं गव्यं नाव्यं पञ्चगव्यम् इति वयं शृणुमः। गव्यं गोर्विकारः गव्यं। नावा तार्यं नाव्यं। नावा इत्युक्ते नौकया नौकया तार्यम्। इदं स्थलम् अथवा इदं तटं नौकया तार्यम् एतत् गव्यं वर्तते। नाम घृतं क्षीरम् एतत् सर्वमपि गव्यमेव। गव्यं नाम गोः विकारः इति गव्यं नाव्यम् इति शब्दयोः अर्थः। तत्र गोयम् इति नाम यत् इति प्रत्ययः, यम् इति साक्षात् मया लिखितं। गोपयसोर्यत् इति एवमेव
नौ इत्यस्मात् अपि यत् प्रत्ययः भवति। नाव्यं गव्यम् इति उदाहरणं दृष्ट्वा एव भवन्तः ज्ञातुं शक्नुवन्ति। गव्यम् इति गव नाम औ इति, नाव्यम् इति नाव इति अस्ति आव् इति। अतः उदाहरणं दृष्ट्वा एव कः आदेशः इति भवन्तः ऊहितुं शक्नुवन्ति। गोयम् इति गो ओकारो वर्तते, ओकारस्य अव्, अतः गव, गव यम्, ओकारस्य स्थाने अव आदेशः, गव्यम् इति जातं, गव्यम्। एवमेव नाव्यम् इत्यत्रापि नौ यम्, नौ यम्, अत्रापि यत् प्रत्ययः नौ, औकारस्य आव् इति आदेशः, नाव यम् नाव्यम्, औकारस्य स्थाने आव् आदेशः। अत्र एचो यवायावः इति सूत्रेण न भवति, नाम वान्तादेशः अत्र न भवति। किमर्थम् इति चेत् तत्र अचि परे इत्युक्तं खलु, अचि परे, अत्र अचि नास्ति। अतः वान्तो इ प्रत्यये इति सूत्रं पुनः पृथक् आरब्धम्। एचो यवायावः इति सूत्रेण अचि परे एव भवति। अत्र अचि परे इति नास्ति, यकारः अग्रे वर्तते, अतः पृथक् सूत्रम् आरब्धम्। इ प्रत्यये, वान्तो इ प्रत्यये नाम यकारादौ प्रत्यये परे ओदौ तोः औ आव् एतौ स्तः। अतः गो इति ओकारस्य औ गव्यम् इति जातम्। एवमेव नौ इति औकारस्य स्थाने आव् इति आदेशः जातः। एवञ्च नाव्यं नाव्यम् तावदेव। अतः महोदय गव्यं परे सर्वदा य स्यात् वा? अत्र वा अस्मिन् सूत्रे वा? अस्मिन् सूत्रे अवश्यं यकारः एव अग्रे भवेत्। ओ। आदौ, यकारादौ प्रत्यये परे इति उक्तं। यकारः अनन्तरं भवति चेत् न। इदानीं तव्यत् तव्यानीयरः इत्यत्र तव्यत् यकारः अनन्तरम् अस्ति, तथा न चलति। आदावेव, प्रत्ययस्य आदौ एव यकारः भवेत्। अत्र यत् इति प्रत्ययः, गोपयसोर् यत्, यम् इति नपुंसके भवति, गव्यं गव्ये गव्यानि इति, तदा यम् इति साक्षात् मया लिखितं। यत् इति प्रत्ययः, यकारः आदौ वर्तते। तत्र बालकौ आगतौ इत्यत्र अपि कथम् एवम् आवेव भवति किल महोदय? तत्र अकारः एव अस्ति यकारस्य स्थाने किल महोदय? तत्र एचो यवायावः इति सूत्रेण, पूर्वसूत्रेण, अनेन सूत्रेण न। अग्रे स्वरवर्णः अस्ति चेत् एचो यवायावः इति सूत्रेण बालकौ इति अस्ति खलु, औ, तर्हि आवादेशो भवति। बालकावागतः वागतौ इति, बालकौ आगतौ बालकावागतौ इति भवति खलु। अनेन सूत्रेण न, एचो यवायावः इति सूत्रेण। अत्र स्वर नास्ति, व्यञ्जन अस्ति। सत्यं। वान्तो इ प्रत्यये, यकारादौ प्रत्यये परे एतत् सूत्रं। स्वरवर्णः अग्रे अस्ति तेन सूत्रेण एचो यवायावः। महोदय यदि बालकौ यातः इति अस्ति तत्र सन्धिः न भवति खलु? न भवति, सन्धिः न भवति। यतोहि यातः इत्यत्र या प्रापणे धातुः, न तु प्रत्ययः। न तु प्रत्ययः, अस्तु। अतः बालकः, बालकौ यातः, याति यातः यान्ति, तत्र यातः इति क्रियापदं, तत्र या इति धातुः, न तु प्रत्ययः। अतः तत्र सन्धिर्न भवति। अतः नाम एतत् सर्वं बहु सूक्ष्मतया दृष्ट्वा पाणिनिना एवं रूपेण सूत्राणि रचितानि। एकमपि उदाहरणं तादृशं न लभ्यते यत् एतद्विरुद्धं स्यात्, अथवा एतद्विरुद्धतया अन्यद् उदाहरणं किमपि लभ्येत यत् पाणिनिना नोक्तं स्यात्। अतः पाणिनिना सूक्ष्मदृष्ट्या सर्वशब्दप्रपञ्चः एव दृष्टः। तथैव खलु ते महर्षयः, महान्तः ऋषयः। ओके, अवगतं वा? तर्हि
महोदय भवता संजय महोदय भवता मेल् कृतमस्ति मया तत् दर्श्यते चेत् कदाचित् न दृश्येत भवद्भिः। श्रूयते महोदय? न श्रूयते, सौण्ड् नागच्छति, वीडियो आगच्छति। क्षम्यताम् एकवारम्। अवश्यम्। फ्लैश यान्तसन्धि गतपर्याये भवता दर्शितमासीत् तथैव। आमामाम्। ओके शेयर एतत् शेयर साउंड ओके। यान्तवान्तादेशसन्धिः हरयिह विष्णविह नायकः पावकः। प्रथमभागः द्वितीयभागः हरे इह हु अ ऋ ए इ हु अ। प्रथमभागे अन्तिमाक्षरम् एकारः अस्ति, द्वितीयभागे आदिमाक्षरम् इकारः अस्ति। हु अ ऋ ऐ इ हु अ। अतः इकारस्य स्थाने ऐ इति आदेशः भवति। हरै एकारस्य इति भवेत्, इकारस्य जातः हरयिह। अतः अत्र यान्तादेशसन्धिः अस्ति। समाप्तं महोदय? न अस्ति नियमः ओ ऐ औ एतेषां वर्णानां स्थाने क्रमेण ऐ औ आय् आव् एते आदेशाः भवन्ति। अग्रे आ इ ई उ ऊ ऋ ऋ लृ ए ओ ऐ औ एतेषु एकः वर्णः अस्ति चेत् सूत्रम् एचो यवायावः एचः क्रमात् ऐ औ आय् आव् एते आदेशाः स्युः अचि परे। यान्तवान्तादेशसन्धिः तदेव पुनः आगच्छति। हरयिह विष्णविह। कोऽपि प्रश्नः अस्ति चेत् प्रष्टुमर्हन्ति। यण् सन्धिः एवं यान्तवान्तादेशसन्धिः इति सन्धिद्वयमेव अद्य स्वीकृतं। तो एकस्मिन्नेव दिने बहु सन्धीन् स्वीकुर्मः तर्हि सन्धिच्छेदः क्लेशकरो भवति। अन्यत्र नाम सन्धिषु यत्र कुत्रापि क्लेशः अस्ति चेत् भवन्तः प्रष्टुमर्हन्ति, प्रश्नार्थम् अवसरः। Mahodaya, like the special case of Vantadesha Sandhi, without Yantadesha, when we have Yakara, Yam, do we have similar kind with Yanta Sandhi also, just a separate Yanta Sandhi? यान्तसन्धिः इति सेपरेट् नास्ति, केवलं वान्तादेशसन्धिरेव। यान्तवान्तादेशसन्धिः इति मिलित्वा अस्ति, यतो अयवायावः आदेशाः भवन्ति, केवलं वान्तादेशः एव, केवलं यान्तादेशः नास्ति। धन्यवादः। ओके।
सन्देहः अस्ति वा कस्यापि? भवतां सन्देहः नास्ति, मम सन्देहः अस्ति। ओके, तर्हि एकं प्रश्नं पृच्छामि। इदानीं सुधी उपास्यः इति इको एणचि इत्यत्र पठितं खलु? सुधी उपास्यः इति अस्ति। सुधी इत्यत्र ईकारस्य स्थाने यकारः उक्तः, अतः सुध्युपास्यः इति जातम्। सुधी इत्यत्र ईकारः इक् इति उक्तम्। एवमेव सु इति उकारः अपि इक् अस्ति खलु? तर्हि तस्य स्थाने यणादेशः कुतो न? कोऽपि अग्रे अच् नास्ति खलु? अग्रे अच् अस्ति खलु, उपास्यः इति अच् अस्ति खलु? परन्तु तत्र तु अन्तिम पार्श्वे नास्ति। सुधी पार्श्वे भवेत् इति केन उक्तं? बहु दूरे तु नास्ति, पार्श्वे एव 1 किलोमीटर् 2 किलोमीटर् दूरे अस्ति वा? तत्रैव अस्ति खलु। पूर्वपदस्य अन्ते तत्र नास्ति। यण् सन्धि अस्ति किल तत्र? हा, यण् सन्धिरेव। प्रश्नः किं? वै नाट् यान्तवान्? यण् सन्धि विषये प्रश्नः। यण् सन्धि सुधी यदुक्तं खलु, उदाहरणम् उक्तं सुध्युपास्यः इति। तत्र सुधी इत्यत्र ईकारः अपि इक् वर्तते, सुधी इति उकारः अपि इक् वर्तते। इक् नाम इ उ ऋ दृ खलु? सु इत्यत्र इक् नाम उकारः, धी इत्यत्र इक् ईकारः। सुधी इति ईकारस्य स्थाने एव यण् इति केन उक्तम् इति प्रश्नः। तत्र वर्णयोः संयोगेन एव सन्धिः भवति। उकारस्य तु संयोगः नास्ति। तत्र संयोगं कुर्मः, यतोहि सु इति उकारस्य स्थाने यकारं कुर्मः, वकारं कुर्मश्चेत् इतोपि सामीप्यं भवति खलु? न भवति वा? व्यञ्जनं भवति चेत् इतोपि सामीप्यं भवति। अग्रे धकारः अस्ति, उकारस्य सूद्युपास्यते इति भवति गुणसन्धिरूपेण, सवर्णदीर्घसन्धिरूपेण। न सु इति उकारस्य वकारः, उकारस्य यण् इत्युक्ते वकारः भवति खलु, मध्वरिः इतिवत्। नाम इकः स्थाने इति उक्तम्। इकः स्थाने संहितायामेव सन्धिः भवति, तत्र संहिता नास्ति इति मम। संहिता अस्ति खलु। इदानीं संहिता इत्युक्ते सन्धिः कर्तुम् इष्यते चेत्, संहिता नाम वर्णानाम् अत्यन्तं सामीप्यं कर्तुम् इष्यते चेत् इति खलु अर्थः। इदानीम् अहं वर्णानाम् अत्यन्तं सामीप्यं कर्तुम् इच्छामि। किमर्थमिति चेत् सु इति उकारः इक् अस्ति, उकारस्य स्थाने वकारं करोमि। अग्रे अच् अस्ति वा? साक्षात् अग्रे नास्ति, परन्तु अग्रे तु अस्ति। उपास्यः इति अग्रे तु अच् वर्तते। साक्षात् इति केन उक्तं? स एव प्रश्नः। अग्रे तु अस्ति खलु। अग्रे नाम साक्षात् इति इदानीं केन उक्तं? नास्ति, केनापि न उक्तं। तर्हि अग्रे उपास्यः इति अच् वर्तते। सुधी एवमेव इति अपि इत्यत्रापि अयमेव क्लेशः। इति अपि, इति इति तकारात् अग्रे यः इकारः अस्ति तस्य स्थाने अपि यण् भवितुमर्हति। इति इति प्रथमः यः इकारः अस्ति तस्य स्थाने अपि भवितुमर्हति यदि तत् स्वीकुर्मः। किमर्थं न भवति? भवतां प्रश्नः नासीत् इति उक्तम्, अतः मया प्रश्नः उपस्थापितः। यथा इदानीं पुस्तकम् इति अस्ति खलु, पुस्तकं किमर्थं नाम संहितायां विवक्षायाम् इत्युक्ते संहितायां विषये इत्युक्ते वर्णानाम् अत्यन्तं सामीप्यं कर्तुम् इष्यते चेत् इत्यर्थः। इदानीं स्वरवर्णस्य स्थाने व्यञ्जनं कुर्मः, इतोपि वर्णानां सामीप्यं भवति, तर्हि संहिता तु अस्ति एव। दोषः भवति इति अपरः विषयः, दोषः न भवेदित्येव प्रयासः अस्माकम्। इदानीं सु इति उकारस्य स्थाने यण् भवति चेत् दोषः सत्यं, दोषः भवति इति सूत्रं न प्रवर्तते इति न, तत्र परिहारः अस्ति। कः परिहारः इत्युक्ते काश्चन परिभाषाः सन्ति। नाम यत्र अस्माकं सन्देहः भवति
सन्देहानां निवारणं कर्तुं परिभाषासूत्रं रचितमस्ति पाणिनिना। नाम इको एणचि इति विधिसूत्रं, नाम यण् आदेशो भवति इति आर्डर्, तर्हि तद् विधिसूत्रम्। विधिसूत्रे ये केचन सन्देहाः भवन्ति तेषां निवारणार्थं परिभाषासूत्राणि भवन्ति, संज्ञासूत्राणि भवन्ति, परिभाषासूत्राणि भवन्ति। इदानीम् इक् इको एणचि इति उक्तम्। इक् इत्युक्ते किम् इति वयं न जानीमः। तन्निमित्तम् आदिरन्तेन सहेता इति प्रत्याहारसूत्रं, संज्ञासूत्रम् उक्तम्। इदानीं सुधी उपास्य इत्यत्र ईकारस्य स्थाने यण् भवति चेत् सत्यं, समीचीनं, योग्यं, परन्तु उकारस्य स्थाने अपि प्रवर्तते, तद्वारणं कथम्? उकारस्य स्थाने यण् सन्धिः न भवति इति वक्तुं प्रमाणं किम् अस्माकं हस्ते अस्ति इति चेत् तत्र तस्मिन् इति निर्दिष्टे पूर्वस्य इति काश्चन परिभाषाः सन्ति। ताः परिभाषाः मया साक्षात् नोक्ताः, यतोहि एवमेव प्रश्नम् उद्भावयामि तदा वदामि इति कृत्वा। इदानीम् उपास्यः इति अग्रे अच् वर्तते, तस्मात् साक्षात् पूर्वं यः इक् वर्तते तस्य स्थाने एव यण् भवति इति तत्सूत्रं कथयति। तस्मिन् इति निर्दिष्टे पूर्वस्य, नाम सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य इति उक्तम्। अव्यवहितं नाम तत्र डिस्टर्ब, नाम विदौट् डिस्टर्बेन्स् इत्युक्ते तत्र बाधां विना अथवा व्यवधानं विना साक्षात् पूर्वं यः वर्णः भवति इक् तस्य स्थाने एव यण् भवति इति तत् परिभाषासूत्रं कथयति। तस्मिन् इति निर्दिष्टे पूर्वस्य, नाम अचि इत्यस्मात् साक्षात् पूर्वं यः इक् वर्तते तस्य स्थाने एव यणादेशः कर्तव्यः, न तु तस्मात् पूर्वम्। अतः सु इत्यत्र उकारस्य न भवति, इति इत्यत्रापि प्रथम इकारस्य यणादेशः न भवति इति तात्पर्यम्। सन्देहो वारितः? तत्रापि वयं वक्तुं शक्यते तस्मिन् इति निर्दिष्टे पूर्वस्य इत्युक्ते पूर्वस्य कस्यापि वर्णः भवतु इति न न, तत्र निर्दिष्टे पूर्वस्य इति अस्ति खलु सूत्रं, केवलं पूर्वस्य इति न। सूत्रस्य कः अर्थः? सप्तमी निर्देशेन विधीयमानं कार्यं, नाम यण् कार्यं वर्णान्तरेण अव्यवहितस्य इति सूत्रस्य अर्थः। वर्णान्तरेण अव्यवहितस्य पूर्वस्य, अवगतं वा? आं महोदय। वर्णान्तरेण अव्यवहितस्य निर्दिष्टे इत्यस्य सः अर्थः, नाम अन्यवर्णेन व्यवधानं न स्यात् इत्यर्थः। तर्हि कस्यापि पूर्वस्य स्वीकर्तुं न शक्यते, साक्षात् पूर्वं यः वर्तते वर्णः स एव स्वीकर्तव्यः। अवगतं? केवलं पूर्वस्य इति नोक्तं, निर्दिष्टे पूर्वस्य। निर्दिष्टे इत्यस्य तत्र नैरन्तर्यमर्थः, निर् इति उपसर्गस्य दिशिरुच्चारणक्रियः निर् इति नैरन्तर्यम् इति तस्य व्याख्यानमस्ति। अतः वर्णान्तरेण अव्यवहितस्य पूर्वस्य इत्यर्थः। सु इति उकारस्य स्थाने वदामश्चेत् तत्र धकारः ईकारः इति वर्णद्वयस्य व्यवधानमस्ति खलु, अन्तरमस्ति, नाम तत्र बाधः वर्तते द्वयोः, तेन उकारस्य न भवति, ईकारस्य एव इति जातम्। महोदय, भवतः एकां कवितां श्रावयतु कृपया। कवितां वा? स्वस्य कृता। स्वस्य कृताः कविताः इदानीं तु कुत्र सन्ति लिखिताः? मनसि सन्ति निश्चयेन। मनसि तु न सन्ति, सर्वे लिखिताः त्यक्ताः इतः। एवं लिखिताः प्रेषिताः प्रकाशिताः सन्ति। पूर्वम् एकवारं प्रेषिताः खलु गणे, भवतः कस्मिंश्चित् गणे अपि प्रेषिताः? न प्रेषितः महोदय। एवं वा? इदमिदानीमेव न, पूर्वं कदाचित् प्रेषिता इति मन्ये, गतवर्षे स्यात् कदाचित्। अवश्यं सन्ति, परन्तु इदानीं कक्षायाम् अनुचितं भवेत्। कक्षा तु समाप्ता प्रायः। समाप्ता? भवान् रेकार्डिङ्ग् कुर्वन् अस्ति खलु? रेकार्डिङ्ग् स्टाप् करोमि।
सम्यक्। कोऽपि प्रश्नः अस्ति? ओके, इतोपि समयः अस्ति, किञ्चित् दर्शयामि। अस्ति, सन्ति कविताः। इतोपि एकः सन्देहः अस्ति तत्र। भवतां सन्देहः नास्ति, मम सन्देहः आगतः। इदानीम् इकारस्य स्थाने यकारः आदेशः इति उक्तम्। इकारस्य स्थाने यकारः, उकारस्य स्थाने वकारः, एवं क्रमेण भवन्ति इति। तत्र इकारस्य स्थाने इत्युक्ते एकं तु ह्रस्वः, दीर्घः, प्लुतः इति सर्वे वर्णाः। यतोहि अणुदित् सवर्णस्य च प्रत्ययः इत्यनेन प्रत्याहारे इ उ ऋ लृ इति सन्ति चेत् सर्वे भेदाः स्वीकर्तुं शक्यन्ते इति तत् सूत्रं कथयति। तर्हि दीर्घः, ह्रस्वः, प्लुतः सर्वः अपि वर्णः स्वीकर्तुं शक्यते। परन्तु इकारस्य स्थाने यकारः एव इति केन उक्तम्? इकारस्य स्थाने कश्चित् वकारं वक्तुम् इच्छति, इकारस्य स्थाने कश्चित् रकारं वक्तुम् इच्छति, तर्हि इकारस्य स्थाने यकारः एव, उकारस्य स्थाने वकारः एव इति केन उक्तम्? तत्रापि एक परिभाषा सूत्रम् अस्ति, तत्र अहं विस्मृतवान्, किन्तु अस्ति यत्र क्रमशः भवति। सत्यम्। एकं तु यथासङ्ख्यमनुदेशसमानाम् इति एकमस्ति, अपरं तु स्थानेन्तरतमः इत्यपि अस्ति। अतः उभयथापि वक्तुं शक्यते। प्रसङ्गे सति सदृशतमः आदेशः स्यात्। नाम यकारः अपि प्रवर्तते, वकारः अपि प्रवर्तते, रकारः अपि प्रवर्तते, सर्वे तु प्रवर्तितुं न शक्यन्ते, एक एव भवेत्। तर्हि कः इति चेत् तत्र एकः एव। कः? अन्तरतमः। अन्तरतमः नाम उच्चारणस्थानं यस्य साम्यमस्ति, यत् समानता अस्ति, स एव वर्णः आगच्छति। कः वर्णः? इदानीं सुधी इति ईकारः अस्ति। ईकारस्य स्थाने यण् आदेशः इत्युक्ते य व र ल चत्वारः प्राप्ताः। तर्हि ईकारस्य उच्चारणस्थानं किम्? इचु यशानां तालु। एवमेव य व र ल इत्यत्र उच्चारणस्थानं किम्? यकारस्य इचु यशानां तालु, वकारस्य दन्तोष्ठं, रकारस्य ऋटुरषाणां मूर्धा, लकारस्य लृतुलसानां दन्ताः। तर्हि स्थान्यनुगुणम् आदेशः, सर्वदा अयं नियमः अस्माभिः स्मर्तव्यः। स्थान्यनुगुणम् आदेशः, स्थानी यथा वर्तते तदनुसारमेव आदेशः आयाति इत्यर्थः। प्रकृते स्थानी कः? सुधी इति ईकारः। ईकारस्य उच्चारणस्थानं किम्? इचु यशानां तालु खलु। तालु, ईकारस्य उच्चारणस्थानं तालु। तर्हि य व र ल इत्यत्र तालुवर्णः कः? यकारः। यतोहि इचु यशानां तालु खलु, यकारः शकारः। तर्हि तत्र यकारस्य एवं ईकारस्य च परस्परम् उच्चारणस्थानम् एकमेव। अतः अत्यन्तं समीपवर्णः यकारः एव भवति, न तु वकारः, न तु रकारः, न तु लकारो वा। अवगतम्? तर्हि तत्र सन्देहः निवारितः अस्ति वा? महोदय, तत्र क्रमशः क्रमेण इति नियमः नास्ति, अपि तु तत्र सामीप्यं, आन्तरतम्यं, साम्यं। आन्तरतम्यं क्रमादिति चेत् यथासङ्ख्यमनुदेशसमानम् इति स्वीकर्तव्यम्। नाम स्थानिनः चत्वारः, आदेशाः चत्वारः, तर्हि क्रमेण आदेशाः भवन्ति इति तदपि वक्तुं शक्यते। परन्तु तत्र किञ्चित् वैमत्यमस्ति, नाम मतभेदः अस्ति। किमर्थमिति चेत् इक् इत्यत्र इ उ ऋ लृ, इ इत्युक्ते 18 भेदाः सन्ति, पुनः उ इत्युक्तेपि 18 भेदाः सन्ति, यवरल इति 4 एव सन्ति। तर्हि कथं बहवः भेदाः अत्र स्थानिनि सन्ति, आदेशे तु 4 एव सन्ति, तर्हि यथासङ्ख्यं कथं भवति इति कश्चन मतभेदः, प्रश्नः अस्ति इति कृत्वा तत् न स्वीकृतं। परन्तु तदपि वक्तुं शक्यते जातिपक्षे। तत्र पीपीटी मध्ये परन्तु क्रमात् एव दर्शनमासीत्। तत्तु एचो यवायवः इत्यत्र दर्शितं। नाम अत्रापि वक्तुं शक्यते, इको एणचि इत्यत्रापि वक्तुं शक्यते।
कथमिति चेत् तत्र इत्वजातिः उत्वजातिः इति समुदायं स्वीकृत्य इ इत्युक्ते इत्वजातिः उ इत्युक्ते उत्वजातिः तर्हि एकैकः एव भवति यत् आदेशे तु एकैकः एव वर्तते य व र ल तत्र तु भेदाः न सन्ति तर्हि यथासङ्ख्यं नाम क्रमेण तदपि वक्तुं शक्यते व्यक्तिपक्षे जातिपक्षे इति भेदः अस्ति तदर्थं व्यक्तिपक्षः जातिपक्षः इति शास्त्रे वर्तते जातिपक्षः स्वीक्रियते चेत् यथासङ्ख्यम् उद्देश्यसमानां व्यक्तिपक्षः स्वीक्रियते चेत् स्थानान्तरतमः इति उभयथापि समाधानं वक्तुं शक्यते तात्पर्यम् एकमेव भवति नाम क्रमेण एव इकारस्य स्थाने यकारः एव ओके अस्तु तर्हि समाप्तः अद्य समापयामः इतोपि सप्ताहद्वये प्रायशः सन्धिप्रकरणं समाप्यते पुनः काव्यम् आरम्भणीयमस्ति किं काव्यं महोदय तत्र पाठ्यक्रमे अस्ति खलु किं किरातार्जुनीयमस्ति वा किमस्ति रघुवंशं द्वितीयसर्गः अस्ति वा दशकुमारचरितं दशकुमारचरितस्य कश्चन भागः महोदय भवानेव पाठयति तदेव तदपि अन्ये पाठयन्ति भो साहित्यिकाः सन्ति रघुवंशं प्रथमसर्गः प्रथमसर्गः कर्णभारम् इति अस्ति नाटकम् भवानेव पाठयतु भवानेव पाठयतु महोदय भवानेव पाठयतु तद् अन्ये पाठयन्ति किमस्ति अवशिष्टकार्याणि सन्ति कारककक्षापि चलति तदा कापि समाप्यते पश्यामः यथा अनुकूल्यं रघुवंशस्य तु सञ्जय महोदय जानाति भवान् पठितवान् एव अहं न पठितवान् परन्तु श्रुतवान् भवान् पूर्वं पठितवान् इति भवान् आसीत् वा भवान् कारके आसीत् सत्यम् आमाम् ओके ओके रघुवंशं तु वारद्वयं पाठितं मम पुस्तकमपि अस्ति प्रकाशितं भवान् तत्र You had said that you will send the link for the book you have written. Can you send the link? Soft नास्ति hard copy एव. So we can order the hard copy. Definitely you can order. विश्वविद्यालयेनैव प्रकाशितं तद् भागद्वयमस्ति नाम सरल नाम किं महोदय शीर्षिका किं शीर्षिका अदर् नेम् किं महोदय पुस्तकस्य शीर्षिका का रघुवंशम् इत्येव विश्वविद्यालयेन प्रकाशितम् अस्माकं यूनिवर्सिटी द्वारा प्रकाशितं 2019 मध्ये एकम् इदानीम् एकं 21 मध्ये एकं प्रकाशितं तत्र दीक्षान्तसमारोहे उद्घाटितं खलु प्रकाशितं सरलव्याख्यानं नाम यथा वयम् इदानीं भाषणं कुर्मः तथैव क्रमेण वर्तते एका वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्ते जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति अस्ति चेत् क्रमेण पञ्चसोपानानि सन्ति पदच्छेदः क्रमेण पदच्छेदः अन्वयः पुनः प्रतिपदार्थः भावार्थः पुनः विशिष्टव्याख्या नाम सरलव्याख्यानं पञ्चसर्गपर्यन्तं व्याकरणविशेषाः दत्ताः नाम तत्र विग्रहः कथं भवति इति अनन्तरं न दत्तं केवलं बहु दीर्घं भवति इतोपि बहु कर्तुं शक्यते परन्तु अलङ्कारविषये कर्तुं शक्यते पुनः व्याकरणविशेषविषये कर्तुं शक्यते कोशादिकं स्वीकृत्य कर्तुं शक्यते बहु बृहत् भवति अतः तावत् इदानीमेव तावत् कृत्वा एव बहु जातं नाम प्रायशः
1500-1600 पेजेस् जातं तद्वयं मिलित्वा। अतः तावदेव कृतम्। वागर्थाविव इत्यत्र अपि यान्तवान्तसन्धिः अस्ति खलु महोदय? वागर्थाविव वागर्थौ इव वागर्थाविव सत्यं समीचीनम्, एवमेव अन्वेष्टव्यम्। अनन्तरं कर्णभारमस्ति, कर्णभारमिति लघुनाटकं, तस्यापि सरलव्याख्यानं लभ्यते, तत् मया न लिखितम्, अन्यैः व्याख्यातमस्ति। ततः एकं कर्णभारमिति एक म्यूसिकल् एवं ड्रामा अपि अस्ति खलु महोदय? संस्कृतभारत्याः एक मोहनलाल् इति एतत् संस्थाने काम्पिटेशन्स् भवन्ति, स्पर्धाः, तत्रापि छात्रैः तद् कर्णभारमिति नाटकमपि प्रदर्शितं। तदपि कदाचित् यूट्यूब् मध्ये भवन्तः पश्यन्तु, कर्णभारम् इति सर्च् कृत्वा पश्यन्तु, नन्दकुमार महोदयेन अभिनयेन सह भवन्तः अपि अभिनयं कर्तुं शक्नुवन्ति। अहं कर्णः कुण्डलौ अभिनयं कृत्वा दर्शितमस्ति, पठितुं शक्यते। पुनः रघुवंशमपि रेकार्ड् कृतं कदाचित् पूर्वं स्यात्, केनचित् कृतं स्यात्, मम रेकार्डिङ्ग्स् अपि कदाचित् अन्येषामपि लभ्यन्ते। रघुवंशस्य स्थापयन्ति अथवा रघुवंशं स्थापयन्ति चेत् वीडियोस् अपि लभ्यन्ते। अद्यत्वे साधनानि बहूनि सन्ति, केवलम् अस्माभिः पठनीयं तावदेव। ओके, तर्हि हेमा भगिन्याः प्रश्नः अस्ति प्रायः, हस्तम् उपरि कृतवती। हेमा महोदय पृच्छतु। आचार्य, भासनाटकेषु दूतघटोत्कचः अस्ति किल, दूतघटोत्कचं किल, तस्य तु कामेण्ट्री सहितं न प्राप्ता अहं, कुत्रापि लभ्यते वा? लभ्यते लभ्यते अवश्यम्, एकवारम् अहमेव दर्शयामि। भासनाटकचक्रमिति एकमस्ति, भासनाटकचक्रम् इति एकम् अस्ति, पश्यतु। तत्र चौखाम्बा प्रकाशनम् इति एकम् एतावत् बृहत् पुस्तकमेकमस्ति। तत्र भासनाटकचक्रमिति सर्वेषां नाटकानां सङ्ग्रहो वर्तते। प्रथमभागः द्वितीयभागः इति कृत्वा नाम त्रयोदशानां नाटकानां सङ्ग्रहः। तत्र एवं व्याख्यानमस्ति, आदौ तु मूलम्, अनन्तरं प्रतिपदार्थः, प्रत्येकं पदस्यापि अर्थः, अनन्तरं हिन्द्यां तात्पर्यमस्ति, हिन्द्यां व्याख्यानं, प्रतिपदार्थः अस्ति संस्कृते, पुनः हिन्द्यां तस्य प्रत्येकं वाक्यस्य अथवा श्लोकस्य अर्थः लिखितः। अतः संस्कृतेनापि अस्ति, पुनः हिन्द्यामपि वर्तते। भासनाटकचक्रमिति भाष्यं तु केवलं हिन्दी भाषायाम् अस्ति वा आचार्य? भाष्यमपि संस्कृतेन लिखितं? भाष्यं संस्कृतेन नास्ति, परन्तु प्रत्येकं शब्दस्य अर्थः लिखितः, प्रतिपदार्थः अस्ति। तादृशम् अस्ति मम सविधे। बलदेव उपाध्याय इति पुस्तकं लभ्यते वा आचार्य क्रेतुं? लभ्यते, लभ्यते, चौखाम्बा विद्याभवन मध्ये लभ्यते। चौखाम्बा विद्याभवन इति भवती सर्च् करोति चेत् तत्र लभ्यते। तत्र फोन् नम्बर् अपि अस्ति, वाराणसी, एतत् 23352263। इदानीम् अस्ति वा न ज्ञायते, परन्तु एतेषां दिल्ल्याम् अपि अस्ति। एवं देहल्यामपि वर्तते। चौखाम्बा सर्वत्र प्राप्यते। चौखाम्बा मध्ये
चौखाम्बा संस्कृतप्रतिष्ठानं, चौखाम्बा पब्लिशिंग हाउस, चौखाम्बा सुरभारती, चौखाम्बा विद्याभवन सर्वत्र प्राप्यते। भासनाटकचक्रम् इति वर्तते। अस्तु अस्तु, थैंक यू। एतदाधारितेव मया एकवारं पाठितं। भासनाटकचक्रम् इति सर्वेषाम् एकत्र सङ्ग्रहः। तर्हि एकैकस्य नाटकस्य अन्वेषणं कर्तव्यम् इति नास्ति। सर्वेषां नाटकानां तत्र प्रतिमानाटकम् एतादृशं बहु सम्यक् अस्ति। तादृशं नाम सर्वं पठनीयं। अस्तु, सत्यं, तदर्थम् आवश्यकमस्ति। इदानीं सर्वं न पठामश्चेदपि यदा समयः आयाति, यदा अवसरः प्राप्यते तदा पुस्तकम् आवश्यकं। सत्यं द्रष्टव्यं चेत् ओके। तर्हि सन्देह महोदय, भवान् रेकार्डिङ्ग् स्थगयतु। एकवारं भवान् उक्तवान्, तर्हि अस्तु अस्तु दर्शयामि, पठन्तु।